सर्वेभ्यः नमो नमः। मम नाम प्रतिभा राजपूत। अहम सही बंद करो। अहम भोपाल नगरे इसे निवसामि। अद्य संस्कृत संभाषण वर्गस्य वर्गस्य समापन समारोह अस्ति। नवेम्बर् मासस्य 6 दिनाङ्कात् एतत् सत्रम् आरब्धम् आसीत्। एतस्मिन् समारोहे भवतां सर्वेषां स्वागतम्। कार्यक्रमस्य आरम्भः सदा सदा सरस्वती वन्दना क्रियते। अहं कस्तूरी पुट्टा भगिनीं निवेदयामि एतासां कृते एतासां कृते। अस्ति महोदय। धवला या शुभ्रवस्त्रान्विता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्कर प्रभृतिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः निःशेषजाड्यापः निःशेषजाड्यापः। धन्यवादाः भगिनी। अतिमधुरा सरस्वती वन्दना। अस्याः संस्थायाः नियमानुसारं इदानीं ध्येयमन्त्रः भविष्यति। इदानीम् अहं ध्येयमन्त्रस्य कृते गौरी धर्माधिकारिणी भगिनी निवेदयामि। कृपया ध्येयमन्त्र गायतु। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृत सदा भक्तो वन्दे संस्कृतमातरं। संस्कृतस्तुते यजन् आत्मानमातरं, वन्दे संस्कृतमातरं, वन्दे संस्कृतमातरं। धन्यवाद भगिनी। धन्यवादाः गौरी भगिनी। अद्य अस्माकं कार्यक्रमे अतिथयः आगताः सन्ति। वयं तेषां हार्दः स्वागतं कुर्मः। अहम् अतिथीनां परिचयस्य कृते मोनिका गर्द्रे भगिनी निवेदयामि यत् सा आगत्य अतिथया परिचयं कारयेत्। नमो नमः। मुख्य अतिथि परिचयः श्री अमित शर्मा। अद्य अस्माकं मध्ये समुपस्थितः श्री अमित शर्मा महोदयः वरिष्ठः पत्रकारः अस्ति। महोदयस्य समाचारपत्रम् अस्ति पत्रिका। महोदयः सेन्धवानगरस्य अतीव लोकप्रियः व्यक्तित्वः, समाजसेवकः, संस्कृतानुरागी च अस्ति। महोदयः 8 वर्षेभ्यः सक्रियः पत्रकारः अस्ति। पूर्वं सः अग्निबाण समाचारपत्रस्य कृते, दैनिक भास्कर समाचारपत्रस्य कृते कार्यं कृतवान्। अधुना सः पत्रिका नाम्ना समाचारपत्रस्य कृते प्रमुखे पदे कार्यं करोति। विभिन्न सामाजिक संगठनानि महोदयं पुरस्कृतं कृतवन्तः। वयं सर्वे गौरवम् अनुभवामः यत् अद्य महोदयः अस्माकं कार्यक्रमे उपस्थितः अस्ति। वयम् एकवारं पुनः महोदयस्य स्वागतं कुर्मः। संस्कृत भारती अमित शर्मा महोदयस्य हार्दं स्वागतं करोतु। सभी अतिथियों को मैं प्रणाम करता हूँ और जिस गति से ये कार्यक्रम जो चल रहा है बहुत ही अच्छा और सभी के लिए सीखने लायक है। जहाँ तक संस्कृत भाषा की बात तो सबसे मीठी भाषा ब्रज भाषा होती है और सबसे व्यवस्थित और सबसे शुद्ध भाषा संस्कृत को कहा जाता है। पिछले सैकड़ों वर्षों में संस्कृत भाषा
भारत का गौरव रही है। हमारे शास्त्र, वेद, पुराण अधिकांश संस्कृत भाषा में ही लिखे गए हैं। वर्तमान स्थितियां जो है वो संस्कृत को लेकर के कमजोर दिखती हैं। मैं स्वयं पिछले 10 वर्षों से पत्रकारिता के क्षेत्र में सक्रिय हूँ और पिछले कुछ वर्षों में आपके सभी लोगों के संपर्क में रहा हूँ। खबरों के माध्यम से चेतन जी के द्वारा जो प्रेस नोट भेजे जाते रहे हैं उनको लगातार हमने प्रकाशित किया है और उसी से ये पता चला हमें कि देश के कई राज्यों में कई बुद्धिजीवी लोग जो संस्कृत के प्रति समर्पित हैं और अपने अपने प्रोफेशन से जुड़े होने के बावजूद भी महत्वपूर्ण समय निकाल के सभी लोग अपना अपना योगदान दे रहे हैं। ये बहुत ही शानदार और मेरी ओर से शुभकामना वाला विषय है। एक विषय ये भी है कि हम जब संस्कृत की बात करते हैं तो मैं भी देख रहा हूँ कि कई युवा भी इसमें जुड़े हुए हैं, कई ऐसे बुजुर्ग भी जुड़े हुए हैं हमारे समाज के, जो संस्कृत जिन लोगों ने काफी लंबे समय से सीखी है, अपनी तैयारियां की है, कुछ ट्रेनिंग ली है और आज वो इस मंच पर आकर के अपने अपनी प्रस्तुतियां दे रहे हैं। ये बहुत ही शानदार अनुभव मेरे लिए। इस जो प्रयास है, ये जो अभियान है, ये कहीं ना कहीं ऐसे युवाओं से दूर है जो अभी संस्कृत के महत्व को समझ नहीं पा रहे। बहुत लंबा समय हमारे देश की आज़ादी के पहले, आज़ादी के बाद में कारण जो भी रहे हों, लेकिन हमने संस्कृत को कहीं ना कहीं एक कमजोर समझा है, या हमारे जो जिम्मेदार जो रहे हैं देश के, उन्होंने संस्कृत को कभी भी आम लोगों के बीच में ले आने का प्रयास नहीं किया। हम इंग्लिश के पीछे भागते रहे, हम अन्य क्षेत्रीय भाषाओं के पीछे भागते रहे, लेकिन हमारी जो 3000 4000 साल पुरानी हमारी जो भाषा है, जिससे हमारे वेद पुराण ग्रंथ लिखे गए हैं, उनको हम पीछे छोड़ते चले जा रहे हैं। मुझे याद है कि हमने स्कूल के बाद में कभी भी संस्कृत का अध्ययन नहीं किया है और जब से सीबीएसई पैटर्न आया है देश में कि बच्चे सीबीएसई की तरफ भाग रहे हैं, परिजन चाहते हैं कि सीबीएसई में बच्चों को पढ़ाएं, उच्च शिक्षा दें, बिल्कुल सही है, होना चाहिए, लेकिन हमारे जो संस्कृत जो हमारा बेसिक है, हमारा जो देश का, हमारी जो हजारों वर्ष की संस्कृति का जो बेसिक है, उसको हम कहीं ना कहीं छोड़ जा रहे हैं। इस पर अब काम करने की आवश्यकता है। संस्कृत भारती पिछले कई वर्षों से लगातार प्रयास कर रही है, लगातार अनगिनत प्रयासों के बाद में आज हम ये दिन देख रहे हैं कि देश भर से वर्तमान में 74 मेंबर्स जो है इस कार्यक्रम में जुड़े हैं और सैकड़ों जो है मेंबर जो जुड़े हुए हैं इस संस्था से, अपने अपने स्तर पे प्रयास कर रहे हैं। मैं भविष्य में कोशिश करूंगा कि ज़्यादा से ज़्यादा आप लोगों के कार्यक्रमों को समाज तक लेके जाऊं, आप लोगों के कार्यक्रमों को ज़्यादा से ज़्यादा प्रकाशित करें। हमारे अन्य अखबार के जो हमारे रिपोर्टर साथी हैं, उन लोगों से हम आग्रह करेंगे कि ज़्यादा से ज़्यादा इस चीज़ को हम दिखाएं और हमारा भी एक निवेदन है ये कि अधिक से अधिक युवाओं को जोड़ने का प्रयास किया जाए, क्योंकि युवा अगर जुड़ेंगे तो स्वाभाविक बात है वो आगे जाकर के अन्य युवाओं को जोड़ेंगे, तो ये चैनल बहुत लंबी बढ़ती जाएगी। बस यही मुझे कहना था और मैं सौभाग्यशाली मानता हूँ कि आज इस कार्यक्रम में आप लोगों के साथ में शामिल हुआ और भविष्य में निवेदन करूंगा कि आप लोग जब भी कार्यक्रम करें, किसी भी माध्यम से मुझे जोड़ने का प्रयास करें। मैं हमेशा उपस्थित रहूंगा और मेरा जो भी सहयोग रहेगा, मैं वादा करता हूं कि उसमें मैं पूरा प्रयास करूंगा। जय हिंद। मुख्य वक्ता परिचयः श्री भरतः बैरागी। अद्य अस्माकं कार्यक्रमे मुख्य वक्तारूपेण समुपस्थितः अस्ति श्री भरतः बैरागी महोदयः। महोदयः
पतञ्जलि संस्कृतसंस्थानम् इत्यस्य प्रदेशाध्यक्षः वर्तते। महोदयः संस्कृतभारत्यायाः मध्यक्षेत्रस्य संयोजकः अपि वर्तते। महोदयः बहुमुखी प्रतिभाशाली, उत्तमः वक्ता, राजनीतिज्ञः, समर्पितः कार्यकर्ता, कुशलनेता च अस्ति। बहूनि सम्भाषणशिबिराणि महोदयेन चालितानि। सर्वदा संस्कृतकार्यार्थं सक्रियः रूपेण तत्परः भवति। अद्य वयं महोदयस्य मार्गदर्शनं प्राप्स्यामः। महोदयस्य कार्यक्रमे स्वागतम्। धन्यवादः। धन्यवाद। भवतां सर्वेषामपि अहं हृदयेन धन्यवादज्ञापनं करोमि यत् भवन्तः सर्वेपि अस्मिन् सम्भाषणशिबिरे संस्कृतं पठित्वा संस्कृतेन एव सम्पूर्णकार्यक्रमं सञ्चालितवन्तः। पुनः महत् हर्षस्य विषयः एषः अस्ति यत् सम्पूर्णभारते भवन्तः सर्वेपि यत्र यत्र स्थाने उपविष्टाः सन्ति ततः अस्मिन् कार्यक्रमे तत् नाटिका भवतु वा गीतायाः पाठनं भवतु वा अन्यानि सर्वाणि अपि कार्याणि भवद्भिः कृतानि तस्य कृते महत् साधुवादः। मित्राणि, संस्कृतं भारतस्य आत्मा अस्ति। संस्कृतम् अस्माकं रक्ते अस्ति। संस्कृतं विहाय भारतस्य चिन्तनं कर्तुं न शक्नुमः। पुनः एषः इदानीं मम मत्ता पूर्ववक्ता यद् उक्तवान्, युवानां मध्ये वा अन्येषां मध्ये तु सत्यं संस्कृतभारती इदानीं 24-25 देशात् अधिकदेशेषु कार्यं कुर्वती अस्ति। 1 कोटितः अधिकजनाः संस्कृतेन सम्भाषणं कुर्वन्तः सन्ति। आबालवृद्धः बहूनि संस्कृतगृहाणि सन्ति। बहूनां बालानां मातृभाषा संस्कृतम् अस्ति। एतत् सर्वं साधितम् अस्ति भवतां तादृशानां कार्यकर्तॄणां महत् परिश्रमेण साधितम् एतत् लक्ष्यम्। संस्कृतम् अस्माकं जीवनस्य अनिवार्यम् अङ्गम् अस्ति। केवल विषयरूपेण पाठनं न, संस्कृतं तु अस्माकं जीवनात् आरभ्य मृत्युपर्यन्तम् एतस्य आवश्यकता अस्ति। 16 संस्काराणां क्रियान्वयनं संस्कृतेन भवति। अतः एवं वक्तुम् एतत् केवल सर्वकारीयजनानाम् एतत् दायित्वं न, अस्माकं सर्वेषामपि महत् दायित्वं नैतिककर्तव्यम् एतदस्ति यद् वयं संस्कृतेन सम्भाषणं कर्तुम् अस्माकं परिवारे ये बालाः सन्ति, युवानाः सन्ति, वृद्धाः सन्ति, तान् सर्वान् प्रेरयामः। मित्राणि, इदानीं कालः संस्कृतस्य कालः। इदानीं भारतसर्वकारेण अपि नूतन शिक्षानीति मध्ये तत् सर्वमपि तत्र स्थापितमस्ति। अहं तु सर्वदा इदानीं वदन् अस्मि, आगामि 10 वर्षाणि संस्कृतस्य सन्ति। इदानीं यः इंग्लैंड यः अस्मान् पराधीनं कृतवान्, अस्माकं भारते संस्कृतं बैंड कृतवान्, तस्य प्राथमिकस्तरे संस्कृतं पाठयन्तः सन्ति। चिन्तयन्तु, सा कालः आगतः अस्ति। पुनः एतत् आङ्ग्लजनानां महत् षड्यन्त्रम् आसीत्। 1785 ईस्वी मध्ये भारते एकं सर्वे भवति। तस्मिन् सर्वे मध्ये अस्य भारतस्य साक्षरता दर कीदृशी आसीत् भवन्तः ज्ञात्वा महत् आश्चर्यं करिष्यन्ति। 1785 मध्ये अस्मिन् भारते प्रत्येक ग्रामे एका संस्कृत पाठशाला आसीत्। 1785 मध्ये भारतस्य साक्षरता दर 95% आसीत्। किन्तु तदेव लॉर्ड मेकाले नाम्ना कश्चन आङ्ग्लः आगच्छति अत्र, तत् सर्वे कारयति, अनन्तरं वदति एषः भारतः अद्य
नो चेत् अग्रे कानिचन वर्षेषु स्वतन्त्रतां प्राप्स्यति एव। किन्तु यदि भारतं स्थायीरूपेण वयं परतन्त्रं कर्तुम् इच्छामः चेत् अत्रत्य शिक्षाप्रणाली परिवर्तनीया। अत्रत्य यद् मूलमस्ति संस्कृतं तत् परिवर्तनीयं। मित्राणि, 1835 मध्ये सः एकां नूतनां शिक्षापद्धतिं स्थापयन्ति। तस्य नाम अस्ति लॉर्ड मेकाले शिक्षापद्धति। और अनन्तरं सः एक उद्घोषम् अपि करोति। 100 वर्षानन्तरं 150 वर्षानन्तरम् एषः भारतः कृष्णवर्णीयाः आङ्ग्लजनाः भविष्यन्ति। काले अंग्रेज भविष्यति अयनया शिक्षापद्धत्या। मित्राणि, 1947 मध्ये 112 वर्षानन्तरम् अस्य भारतस्य यद् जनगणना भवति 1951 मध्ये, तदा एषः भारतः 90% अनपढ़ जातः आसीत्। चिन्तयन्तु, 1785 मध्ये 95% साक्षर भारतः, 1951 मध्ये 90% अनपढ़ अभवत्। कथम् एतत् भवितुमर्हति? किन्तु एतत् सर्वमपि सुनियोजितः षड्यन्त्रः कृतः तैः। ते जानन्ति स्म संस्कृतं केवलं भाषा नास्ति। संस्कृते सम्पूर्ण भारतस्य ज्ञान विज्ञान परम्परायाः भण्डारम् अस्ति। यदि एते जनाः संस्कृतं पठिष्यन्ति तर्हि एते उन्नताः भविष्यन्ति। अन्ये अस्मान् कथम् अङ्गीकारं करिष्यन्ति? ते ज्ञात्वा एतत् सर्वं षड्यन्त्रं कृतवन्तः। तस्य कारणात् एषः भारतः अधःपतनं जातमस्य। पुनः स्वतन्त्र भारतस्य यः सर्वकारः आसीत् सोऽपि तथैव कार्यं कृतवान् यथा आङ्ग्लजनाः कृतवन्तः आसन्। तो मित्राणि, 2024 मध्ये वयं पश्यामः चेत् भारतीय परंपरा मध्ये अद्य यः युवानः अस्ति तस्य श्रद्धा नास्ति। भारतीय परंपरा, भारतीय संस्कार, भारतीय वेशभूषा, भारतीय खान पान, एतत् सर्वस्मिन् विषये भवन्तः पश्यन्तु। अस्माकं सनातनी जनाः ये सन्ति ते सर्वेपि विमुक्ताः जाताः सन्ति। अस्माकं परिवार व्यवस्था ध्वस्त कृतवन्तः। केवल भोग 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 एतत् एव अस्मिन् भारते इदानीं प्रचलत् अस्ति। विश्वस्य सर्वासामपि समस्यानां निवारणं कुत्रचित् अस्ति चेत् अस्मिन् संस्कृतिः अस्ति। संस्कृतमेव अस्ति वसुधैव कुटुम्बस्य वार्तां करोति। संस्कृतमेव अस्ति सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया एतस्य चर्चां करोति। संस्कृतमेव अस्ति परदारेषु मातृवत् भावः। अन्यस्मिन् संस्कृते तादृशः भावः नास्ति। ते तु केवल उपभोगं चिन्तयन्ति। अन्यस्य यद् अस्ति तद् मम कथं भवेत्, अस्मिन् विषये तेषां चिन्तनमस्ति। किन्तु अस्माकं पूर्वजाः ऋषि परम्परायां तु एतदस्ति, अन्यस्य यत् किमपि अस्ति तद् मम कृतं, तद् मृत्तिका समानमेव अस्ति। और पुनः मातृदेवो भव, पितृदेवो भव, अतिथिदेवो भव, एतत् सर्वं कुतः आनीष्यन्ति? एतत् सर्वं संस्कृते एव निहितम् अस्ति। संस्कृते एव अस्ति कि समरसता, संस्कृते एव अस्ति परस्य सुखस्य कामना, संस्कृते एव अस्ति कि भारतस्य विश्वस्य कल्याणं भवतु, संस्कृते एव अस्ति अन्यस्य कृते जीवनं, संस्कृते एव अस्ति समरसता, संस्कृते एव अस्ति पर्यावरणस्य संरक्षणं, संस्कृते एव निहितम् अस्ति जल संरक्षणम्। एतत् सर्वं मित्राणि केवल संस्कृते एव प्राप्तुं शक्नुमः। पुनः अद्यतने समसामयिक समस्यानामपि समाधानं संस्कृतम् अस्ति। इदानीं सम्पूर्ण भारतं यदि एकसूत्र मध्ये कोऽपि बन्धनं करोति चेदस्ति तदस्ति संस्कृतं। कन्याकुमारी तः कश्मीर पर्यन्तं संस्कृतेन एव सर्वाणि कार्याणि सिद्धानि भवन्ति। मन्दिरे यदि अहं यत्र उपविष्टः अस्मि तत्र सर्वे भवन्तु सुखिनं वदन्ति, तर्हि रांची मध्येपि तथैव भवन्ति, मुम्बै नगरे अपि तथैव भवति। विश्वस्य कल्याणं संस्कृते निहितम् अस्ति। और पुनः सः कालः आगतः अस्ति। पुनः भारतस्य प्रतिष्ठा वर्धमाना अस्ति। सम्पूर्ण विश्व
इदानीं बहु त्रस्त अस्ति, तर्हि तस्य त्रस्तायाः निवारणं संस्कृते अस्ति, भारते अस्ति। तो मित्राणि, अस्माकं नैतिककर्तव्यमस्ति अस्य भारतस्य परिवर्तनस्य यत् चित्रं जायमानम् अस्ति, एषा भारतः माता पुनः परं वैभवं प्राप्यन् अस्ति। अस्मिन् समये नियतिना ईश्वर प्रदत्त अस्माकं कृते एतद् अवसरम् अस्ति। वयं संस्कृतं स्वीकृत्य एतस्य राष्ट्रस्य पुनरुत्थानं कुर्मः। एक चरित्रवान् पीढी निर्माणं कृत्वा राष्ट्रभक्तानां निर्माणं कृत्वा पुनः समाजाय दद्मः। एतद् नैतिकदायित्वम् अस्माकम् अस्ति। और वयं सर्वेपि निश्चयेन सौभाग्यशालिनः स्मः। वयं पराभवकालः दृष्टवन्तः भारतस्य। 10 वर्षपूर्वं कीदृश भारतः आसीत्, इदानीं कीदृश भारतः अस्ति। तो एतस्य द्वयोः कालयोः सन्धि मध्ये आवयोः जन्म जाता अस्ति। तर्हि अस्माकं नैतिकं दायित्वम् अस्ति, अस्माकं परिवारात्, अस्माकं गृहात् एतद् आरम्भं भवतु। मम पुत्रः संस्कृतेन सम्भाषणं कुर्यात्, मम पुत्री संस्कृतेन सम्भाषणं कुर्यात्, मम परिवेशी संस्कृतेन सम्भाषणं कुर्यात्। एतद् दायित्वम् अस्माकम् अस्ति मित्राणि। कारणम् ईश्वर प्रदत्त एषः अवसरः संस्कृत भारत्या सह योजनम् अस्माकं योजितम् ईश्वरेण एक सुअवसरः अस्ति। तो अस्य सुअवसरस्य लाभं स्वीकृत्य वयं कथं भारतमातुः सेवां कर्तुं शक्नुमः, अस्मिन् विषये चिन्तनस्य आवश्यकता अस्ति। पश्यतु, अस्माकं पूर्ववर्तीजनाः ये ज्येष्ठाः आसन्, श्रेष्ठाः आसन्, ते देशस्य कृते स्वकीय जीवनं दत्तवन्तः। अद्य पुनः एषः बौद्धिककालः अस्ति, एषः पुनः सामरिककालः अस्ति, पुनः एकः क्रान्तिः करणीया अस्ति। वयं सर्वेपि संस्कृतं स्वीकृत्य सुदृढ भारतः, संपन्न भारतः, शिक्षित भारतः, समरस भारतः, शक्तिशाली भारतस्य निर्माणं करिष्यामः। कारणं संस्कृते विज्ञानम् अस्ति मित्राणि। संपूर्ण साहित्यं संस्कृते निहितम् अस्ति। पश्यतु, वेदाः सामान्याः न, इदानीं सम्पूर्ण विश्वे तस्य उपरि कार्यं प्रचलत् अस्ति। पुनः यद् वयं परम कंप्यूटर् सङ्गणकस्य यद् चर्चा प्रचलत् अस्ति, अस्माकं पाणिनि महोदयः यद् व्याकरणं रचितवान् अस्ति, 2300-2400 वर्षपूर्वं सकुट भाषारूपेण संस्कृतस्य रचनां कृतवान् अस्ति। आगामी वर्षेषु सङ्गणकस्य भाषा संस्कृतं भवतु, तन्निमित्तम् अस्माकं परिश्रमस्य आवश्यकता अस्ति। अस्माकं सर्वेषामपि तत्र ध्यानाकर्षणस्य आवश्यकता अस्ति। वयं बालानां पठनं कारयामः। संस्कृतं पठित्वा ते वैज्ञानिकाः भवन्तु, साहित्यकाराः भवन्तु, व्याकरणाचार्याः भवन्तु, वास्तुविदाः भवन्तु, ते अभियन्ताः भवन्तु, चिकित्सकाः भवन्तु। एतत् सर्वमपि अस्मिन् भारते सन्ति, किन्तु वयं न जानीमः। कारणं वयं संस्कृतं न जानीमः। यः संस्कृतं जानाति सः विज्ञानं न जानाति, यः विज्ञानं जानाति सः संस्कृतं न जानाति। किन्तु इदानीं कालः आगतः, इदानीम् अस्माकं बालः विज्ञानं पठतु, संस्कृतं पठतु। एतद् आरम्भः स्वगृहात् करणीयः। मम पुत्रः विज्ञानं पठति चेत् सः संस्कृतमपि पठिष्यति। और अहं भवतां कृते वदामि, इदानीं मम समीपे अत्र मध्यप्रदेश सर्वकारे संस्कृत बोर्ड अस्ति, तस्य दायित्वम् अस्ति। अहं भवतां कृते वदन् अस्मि, मध्यप्रदेशे इदानीं LKG UKG संस्कृत माध्यमेन आरम्भः कृतः अस्ति। एक प्रयोगरूपेण जिला केन्द्रेषु इदानीम् आरब्धः। तर्हि अग्रे गत्वा एतस्य विस्तारः करणीयः। इदानीम् आधुनिक गणित यद् अस्ति, तेन सह वैदिक गणितं पठतु, तादृशः पाठ्यक्रमः निर्मितः अस्ति। अस्माकं कार्यकर्तारः एतत् साधितवन्तः। तो अस्माकं दायित्वम् अस्ति, सम्पूर्ण भारतात् अत्र सर्वेपि ज्येष्ठाः भ्राता भगिन्यश्च सन्ति। अतः स्वगृहात् एतत् आरम्भं कुर्वन्तु। पुनः न त्यक्तव्यं। पश्यतु, गीता सामान्यं नास्ति। प्रथम डिप्रेशन मध्ये आगतः आसीत् अर्जुन, तस्य मोटिवेशनं कृतवान् आसीत् भगवान् श्रीकृष्ण। तद् औषधि अस्ति गीता।
इदानीं सम्पूर्ण समाजे वयं पश्यामः चेत् अस्थिरता अस्ति, धैर्यं नास्ति, आत्महत्यां कुर्वन्तः सन्ति, परिवारः विच्छेदः भवति। इदानीं सा विवाहः भूत्वा तत्क्षणं सम्बन्ध विच्छेदः भवति। एतत् सर्वमपि यदि वयं निवारितुम् इच्छामः चेत् स्वपरिवारे प्रतिदिनं न्यूनातिन्यूनम् एक श्लोकस्य पाठः भवतु। तेन परिवारस्य तद् संगठनं भविष्यति, परिवारे सामञ्जस्य आगच्छति। पुनः यः सन्ततिः अस्ति, शिशुः अस्ति, बालाः सन्ति, तेषां मध्ये धैर्यम् आगमिष्यति। तस्मात् कारणात् सः सुदृढः भविष्यति। सुदृढः भविष्यति चेत् निश्चयेन अग्रे गत्वा सः राष्ट्रस्य कृते, समाजस्य कृते कार्यं करिष्यति। अतः अहं स्वं योजित्वा मम निवेदनम् अस्ति, स्वगृहात् रामकृष्ण ध्रुव प्रह्लादः भवन्तु। स्वगृहात् गीता गार्गी सीता सावित्री तादृशी मातृशक्तीनां निर्माणं भवतु। एक चरित्रवान् पीढी निर्माणं कृत्वा अस्य राष्ट्रस्य कृते समर्पयामः। वयं तु अस्माकं पूर्वजः उक्तवन्तः, कृते प्रयत्ने किं न लभेत्। वयं धीर भगीरथ वंशो अस्माकं, वयं तु कृतनिर्धारः। अस्माकं वंशजः भगीरथः अस्ति, यः गङ्गाम् आनीतवान् आसीत्। अस्माकं वंशजः विश्वामित्रः अस्ति, यः पृथक् विश्वस्य ब्रह्माण्डस्य निर्माणं कृतवान् आसीत्। तो तादृशः शक्तिशालिनः बौद्धिक सम्पदातः युक्ताः अस्माकं पूर्वजाः आसन्। अतः मित्राणि, इदानीं कालः अस्ति, एषः वर्गः इदानीं समाप्तः न। इदानीं तु इतः परम् अस्माकं दायित्वस्य निर्धारणम् अस्ति, इतः परम् अस्माकं कार्यस्य निर्धारणम् अस्ति, इतः परम् अस्माकं नैतिक दायित्व निर्माणस्य समयः अस्ति। अतः भवन्तः सर्वेपि अद्य आरभ्य अस्मिन् राष्ट्रयज्ञे स्व आहुतिं यच्छन्तु। जीवनं तु नश्वर अस्ति मित्राणि। एषा जन्मं प्राप्तवन्तः, निश्चयेन मृत्यु अस्ति अस्य शरीरस्य। किन्तु विवेकानन्दः वदति स्म, एकस्मिन् वृक्षे बहूनि पुष्पाणि विकसन्ति, मलिनानि भवन्ति, धन्यं तदेव पुष्पम् अस्ति यत् पुष्पम् ईश्वर चरणायां समर्पितः भवति। तो अस्माकमपि एतत् जीवनरूपी पुष्पं मातुः कृते भवतु, संस्कृत मातुः कृते भवतु, भारत मातुः कृते भवतु, समाजस्य कृते भवतु। तदेव एतत् जीवनं सफली भविष्यति। नो चेत् भोजनं, खादनं, निद्रा एतत् सर्वं तु पशु अपि कुर्वन्ति। वयं मानवाः स्मः, अमृतस्य पुत्रः एतदर्थं स्मः। वयम् अमृतस्य पुत्रः इति विवेकानन्दः उक्तवान् आसीत्। वेदो वाक्यमस्ति एतत्। अमृतस्य पुत्रः तु ऋषि उत्तर कार्यं करोति। एतद् मम उत्तरदायित्वम् अस्ति। अहं समाजे आगतः अस्मि, तो इदानीं समाजात् अहं यत् स्वीकृतवान् अस्मि तद् द्विगुणितं कृत्वा अहं समाजाय ददामि। पुनः एकं वाक्यम्, एकोऽहं बहुश्यामः। अहम् एकः अस्मि, किन्तु मत्तादृशाः तथाधिक करोमि अहं, तदेव एतत् जीवनं सफली भविष्यति। अतः सर्वेपि भ्राता भगिन्यः अत्र सन्ति, भवन्तः एकैकपि शत भगिन्यः भवन्तु, भ्रातरश्च भवन्तु, देशभक्तानां निर्माणं कारयन्तु, संस्कृत भक्तानां निर्माणं कुर्वन्तु। एकं व्रतं स्वीकुर्वन्तु, 10 निमेष 20 निमेष न्यूनातिन्यूनं भोजन समये इतः परम् अस्माकं गृहे संस्कृतेन एव सम्भाषणं भविष्यति। तदा एव नैतिकता आगमिष्यति मित्राणि, तदा एव आत्मबलम् आगमिष्यति। अहं धैर्येण वक्तुं शक्नोमि, मम पुत्री संस्कृतेन सम्भाषणं करोति। अहं धैर्यं वक्तुं शक्नोमि, मम पुत्रः संस्कृतं पठति, मम पुत्री संस्कृतं पठति। अतः सर्वेपि एकं लक्ष्यं स्वीकुर्वन्तु, वन लाइफ वन मिशन। इतः परम् अस्माकं जीवनस्य एकमेव लक्ष्यं, मम परिवारस्य सम्यक् रूपेण संस्कृतमय वातावरणं भवतु, अन्य परिवेशिणामपि पाठनं करोमि। एतदेव जीवनस्य लक्ष्यं भवतु। कारणं, यदि परिवारे संस्कृतम् अस्ति तर्हि राम तादृश पुत्र भवतां गृहे भविष्यति, सीता तादृशी पुत्र वधू भवतां गृहे भविष्यति, गार्गी तादृशी पुत्री गृहे भवितुमर्हति। एतत् सर्वं साधितुं केवल एकमेव साधनम् अस्ति, तदस्ति संस्कृतं। पुनः संस्कृतं कुटुम्बं भवतु भवतां,
भवतां मित्राणि यानि सन्ति ते सर्वेपि संस्कृतेन सम्भाषणं कुर्युः, अस्मिन् विषये प्रयत्नं कुर्वन्तु इति एव मम शुभाशयः। भवन्तः सर्वेपि महत् आनन्देन एतत् कार्यं सम्पादितवन्तः। महत् उत्साहः अस्ति। एषा सा सागर भगिनी कश्चन अस्ति, सा काचित् अस्ति, सा संस्कृत गीतं गायन्ती आसन्। एषा सः महोदय रांचीतः अस्ति। सम्यक् रूपेण सर्वेपि भवन्तः संस्कृतं पठितवन्तः, अधीतवन्तः, अङ्गीकारं कृतवन्तः। तो एकं व्रतं स्वीकुर्वन्तु अद्य आरभ्य। मम गृहे संस्कृतेन सम्भाषणं निश्चयेन भविष्यति। अद्य आरभ्य अहं संस्कृत भारत्याः समर्पित कार्यकर्ता अस्मि और मम एतत् नैतिक दायित्वम् अस्ति संगठनस्य वर्धनम् अहं निश्चयेन करिष्यामि। यथा एकः चेतनः बहूनां चेतनां दत्तवान् अस्ति, तथा भवन्तः सर्वेपि चेतनः भूत्वा चेतनां प्रसारयन्तु, संस्कृतमय वातावरणं कुर्वन्तु, एतादृश वर्गाणां सञ्चालनं कुर्वन्तु। निश्चयेन एकं दिनं तादृशम् आगमिष्यति। भव्यं तन्मद अद्भुत दृश्यं कांक्षे वीक्षितुम् आसु, यस्मिन् दिवसे संस्कृत भाषा विलसित जगति सर्वे। तो संपूर्ण विश्वे संस्कृत भाषा भविष्यति, तद् स्वप्नं द्रष्टुम् अहम् इच्छामि। प्रतिगृहं संस्कृत गृहं भविष्यति, तादृशं स्वप्नं द्रष्टुम् अहम् इच्छामि। तादृशं स्वप्नं भवतां मस्तिष्के भवतु, उद्घाटिते नेत्रे द्रष्टुं प्रयासं कुर्वन्तु। निश्चयेन वयम् एतत् सर्वं प्राप्स्यामः। कारणम् इदानीं भगवत् रामः आगतः अस्ति भारते, पुनरपि प्रतिष्ठा जाता अस्ति, पुनः भारतस्य प्रतिष्ठा विश्वे जायमाना अस्ति, भारतः प्रभुत्वं प्राप्यन् अस्ति। तो अस्मिन् राष्ट्रयज्ञे ईश्वरेण प्रदत्त शास्त्रम् अस्माकम् अस्ति संस्कृतम्। एतत् संस्कृतं स्वीकृत्य, संस्कृत व्रतं स्वीकृत्य वयं समाजं प्रति गच्छामः तर्हि एकं संस्कृतं भाषा भेदं नाशिष्यति, एकं साधनं संस्कृतं जाति भेदं नाशिष्यति, एकमेव संस्कृत साधनं भ्रष्टाचारं समापिष्यति, एकमेव संस्कृत साधनं दुराचारं समापिष्यति, एकमेव संस्कृत साधनं चरित्रस्य निर्माणं करिष्यति, एकमेव संस्कृत साधनं राष्ट्रभक्तानां निर्माणं करिष्यति, एकमेव संस्कृत साधनं समरस समाजस्य निर्माणं करिष्यति। अतः सर्वासां समस्यानां यदि कुत्रचित् समाधानम् अस्ति चेत् केवल संस्कृते अस्ति। तस्य राष्ट्रस्य कृते जीवनं भवतु, संस्कृत मातुः कृते जीवनं भवतु और अस्माकं सर्वेषामपि योगदानं तत् गिलहरी इव भवतु। यथा सेतुबन्धन समये गिलहरी कृतवती आसीत्, तादृशम् अस्माकं एकं योगदानं भवतु। भवन्तः सर्वेपि अग्रे सुखिनः भवन्तु, स्वस्वकार्ये यशं प्राप्नुवन्तु, संस्कृत मातुः सेवां कुर्वन्तु, राष्ट्रस्य कृते समर्पिताः भवन्तु। एतदेव मम शुभाशयः। पुनः बहु शुभाशयः विशेषरूपेण चेतन महोदयस्य कृते, यः एकसूत्ररूपेण सम्पूर्ण भारतं बन्धितवान् मालारूपेण। भवन्तः सर्वेपि एतद् भारतमातुः मालां भूत्वा एतस्य एकम् आभूषणं भवतु, एतस्याः कृते भवन्तः स्वकीयजीवनं यच्छन्तु। एतदेव मम शुभाशयः। वदतु संस्कृतं, जयतु भारतं। सर्वेभ्यो नमस्कारः। बहु धन्यवाद। भारत माता की जय। धन्यवादः महोदयः, भवान् बहु उत्तमरूपेण विषयस्य उपस्थापनं कृतवान्। जय। बहु सम्यक् उक्तवान्, यदि भवान् राम एव पुत्रम् इच्छति तर्हि अस्माकं गृहं संस्कृत गृहं भवेत्। धन्यवादः। सर्वे अतिथानां दर्शकानाम् आगताः आभारं प्रदर्शयतु। अहं सेन्वा नगरस्य संस्कृत भारत्याः संयोजिका श्रीमती ज्योत्स्ना अग्रवाल भगिनीं निवेदयामि यत् सा आगत्य सर्वेषाम् आभार प्रकटयेत्। सर्वेषां नमो नमः। अहं ज्योत्स्ना अग्रवाल संस्कृत भारत्या सेन्ध्वा विकास खण्डस्य संयोजिका। भवतां सर्वेषां कृते धन्यवादं ज्ञापयामि। भवन्तः सर्वे अल्पनिवेदन अत्र आगतवन्तः। अहं सर्वेषां छात्राणां कृते अपि धन्यवाद ज्ञापयामि, यत् ये 3 मासा यावत् नियमितरूपेण अत्र पठितुम् आगतवन्तः।
आशा अस्ति यतः भवन्तः भविष्यकाले अपि एतादृशं सहयोगं दास्यामि। सर्वेभ्यः एकवारं पुनः धन्यवादं करोमि। चेतन महोदय, कुसुम भगिनी, संजय महोदय, अनुपमा भगिनी अपि धन्यवादं करोमि। ते सर्वेषाम् अतिप्रयत्नं करोति। अहम् अमित शर्मा महोदयम् अपि धन्यवादं करोमि। अहं बैरागी महोदय अपि धन्यवादं करोमि। वयं महोदयस्य मार्गदर्शनम् अतिशोभनं प्राप्स्यसि। एकवारं पुनः सर्वेषां धन्यवादं करोमि। धन्यवादः भगिनी। इदानीं कल्याण मन्त्रार्थ लीना भगिनीं निवेदयामि यत् सा आगत्य कल्याण मन्त्रं वदेत्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादाः लीना भगिनी। इदानीम् अहं सूचनां दातुं श्रीमती कमला शर्मा महोदया निवेदयामि यत् सा अस्माकम् अग्रिमकक्षायाः सूचनां ददातु। अहं कमला शर्मा सेन्द्वानगरस्य संस्कृतभारत्या बालकेन्द्रप्रमुखा अस्मि। अस्माकम् आभासीय संस्कृतसम्भाषणकक्षाया अद्य समापनं जातम्, किन्तु चिन्ता मास्तु, अस्माकं नूतनकक्षा आगामी मासः अर्थात् फरवरी मासस्य 12 दिनाङ्कतः आरम्भः भविष्यति। ये पूर्वपठितवन्तः ते अपि पुनः आगन्तुं शक्नुवन्ति। पञ्जीकरणस्य कृते लिङ्क् श्वः वयं प्रेषयिष्यामः। भवन्तः कृपया भवन्तः मित्रान् सम्बन्धित इतोपि परिचयजनान् आमन्त्रितं कुर्वन्तु। धन्यवादः। सर्वेभ्यः धन्यवादाः। इति श्री नमः शिवाय। नमः शिवाय।